अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदिनः अद्य गुजरात यात्रायाः द्वितीयं दिनं। शौर्ययात्रायां स्यात् सम्मिलितः असौ। जनसभामपि सम्बोधयेत्। सोमनाथ मन्दिरस्य रक्षायां हौतात्म्यप्रतीकभूतम् इदं पर्व। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजकोट नगरे वाइब्रेंट गुजरात क्षेत्रीय सम्मेलन इत्येतस्य कुर्यात् उद्घाटनम्। स्थानीयोद्योगान् सशक्तान् विधातुमस्ति सम्मेलनस्य उद्देश्यम्। केन्द्रीय गृह सहकारिता मन्त्रिणः अमित शाहस्य अद्य केरल यात्रा। असौ भारतीय जनता पार्टी इत्येतस्य मुख्य समूहेन राष्ट्रिय जनतान्त्रिक संयुत्याः नेतृभिः राज्ये स्थानीय निकायानां नवनिर्वाचितैः च प्रतिनिधिभिः समं समाचरेत् मन्त्रणाम्। ईरान देशे प्रशासन विरोधि प्रदर्शनं तीव्रम्। प्रशासनेन प्रदत्ता प्रदर्शनकारिणः विरुध्य दृढक्रियान्वयनाय सञ्चेतना। डोनाल्ड ट्रम्प इत्यसौ उक्तवान्, ईरान देशस्य दृष्टिः स्वातन्त्र्ये संयुक्तराज्य अमेरिका कुर्यात् सर्वसम्भव सहयोगम्। खेल वार्तायां खेलो इंडिया इत्येतस्य द्वितीय संस्करणस्य अभवत् भव्यं समापनम्। स्वर्णत्रयं प्राप्य कर्णाटकदलेन क्रीडासु अधिगतं प्रथमं स्थानम्। तमिलनाडुदलं द्वितीये, मणिपुरदलं च तृतीये स्थाने। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य सौराष्ट्रस्य राजकोट नगरे वाइब्रेंट गुजरात क्षेत्रीय सम्मेलन इत्येतस्य उद्घाटनं कुर्यात्। एतत् सम्मेलनं गुजरात प्रशासनस्य महत्वाधायि उपक्रमान्, राज्यस्य प्रत्येकक्षेत्रस्य विशेषक्षमताः विकसयितुं वैश्विकनिवेशेन च योक्तुं मञ्चत्वेन अस्ति। गुजरात राज्यस्य औद्योगिक प्रगतिप्रतीकभूतम् इदं वैश्विकसम्मेलनं राजकोट नगरस्य मारवाड़ी विश्वविद्यालये आयोज्यते। तस्य उद्देश्यं स्थानीय संसाधनानाम् उद्योगानां च परिज्ञानं प्रकृत्य तेषां राष्ट्रियैः अन्ताराष्ट्रियैः च आपणैः समायोजनम् अस्ति। एतस्मिन् सम्मेलने कृषि उत्पादकानि, शोधसंस्थानानि, अन्ताराष्ट्रिय सहायकाः च सम्मिलिताः स्युः। प्रशासनानुसारम् एतस्मिन् सम्मेलने 1500तः अधिकानि सम्बद्धानि सन्धिपत्राणि हस्ताक्षरितानि गतानि स्युः इति सम्भावना अस्ति, येन निवेशस्य तकनीकसहयोगस्य आजीविकायाः च नवावसराः उत्पद्येरन्। एतत् उपक्रमं प्रधानमन्त्री नरेन्द्र मोदी, मुख्यमन्त्री भूपेन्द्र पटेलः च क्षेत्रीयाकाङ्क्षाः वैश्विकावसरैः योजकरणनीतित्वेन प्रस्तुतवन्तौ। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी ह्यः आध्यात्मिकपरम्परायाः प्रतीकभूते सोमनाथ स्वाभिमान पर्वणि सम्मिलितः जातः। गुजरात राज्ये प्रवर्तमानस्य सोमनाथ स्वाभिमान पर्वणः तृतीयः दिवसः आसीत्। एतस्मिन् कार्यक्रमे समस्तदेशात् श्रद्धालवः प्राप्नुवन्ति। अनेन सहैव मन्दिरपरिसरे 270 होरापर्यन्तं सततम् ओम् इत्येतस्य जपः अभवत्, यत्र प्रधानमन्त्री मोदी दिव्यस्य ओङ्कारमन्त्रस्य जपं विहितवान्। प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रतिभागिता भारतस्य समृद्ध सांस्कृतिकस्य आध्यात्मिकनिधेश्च संरक्षणाय उत्सवाय च तदीय प्रतिबद्धतायाः पुष्टिं करोति। अयं कार्यक्रमः सोमनाथ मन्दिरे प्रथमाक्रमणस्य पश्चात् अखण्डभावनायाः सभ्यतागतनिरन्तरतायाः सहस्रवर्षपूर्त्यवसरे आयोज्यते। तत्र हि प्रधानमन्त्री नरेन्द्र मोदी सोमनाथ मन्दिर परिसरे एकस्य ड्रोन इत्येतत् परस्य प्रदर्शनस्य अपि अवलोकनं विहितवान्। अवधेयमस्ति यत् अद्य प्रधानमन्त्री मोदी प्रातः प्रायः पादोनदशवादने भारतमातुः अगणितवीरपुत्रेभ्यः समर्पितशौर्ययात्रायां प्रतिभागितां कुर्यात् इति। अस्यां यात्रायाम् 8,100 अश्वानां प्रतीकात्मकशोभायात्रा भवेत्, या वीरत्वस्य हौतात्म्यस्य च प्रतीकभूता अस्ति। केन्द्रीय गृह सहकारिता मंत्री अमित शाह अद्य केरल यात्रायां गच्छति।
तत्र हि असौ भारतीय जनता पार्टी इत्येतस्य मुख्यसमूहेन अथ राष्ट्रियजनतान्त्रिकसंयुत्याः नेतृभिः राज्ये स्थानीयनिकायानां नवनिर्वाचितैः प्रतिनिधिभिः समं मन्त्रणां समाचरेत्। तत्रैव गृहमन्त्री अमितशाहः जयपुरे गतदिने नवनियुक्तेभ्यः आरक्षिकर्मिभ्यः नियुक्तिपत्रं प्रदत्तवान्। असौ एतस्मिन् कार्यक्रमे 9,000 युवकेभ्यः नियुक्तिपत्राणि वितरितवान्। आरक्षि अकादमी परिसरे आयोजिते कार्यक्रमे अमितशाहः सम्बोधयन् उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतप्रशासनेन सार्धशतवर्षपूर्वं विहितानां गौराङ्गानां विधिनियमाः समापिताः। भारतीयन्यायसंहितायाः प्रवर्तनस्य च कार्यं कृतम्। अनेन सहैव महिलाभ्यः बालकेभ्यः च एकं पृथक् एव अध्यायं विधाय महिलासुरक्षायाः बालसुरक्षायाः च नवीनाध्यायमपि आरब्धवान्। मोदी जी के नेतृत्व में भारत सरकार ने 150 साल पहले बने अंग्रेजों के कानून को समाप्त कर भारतीय न्याय संहिता को इंट्रोड्यूस किया है। ढेर सारे परिवर्तन ऐसे किए हैं जिससे नागरिकों के अधिकारों की सुरक्षा होगी। इसके साथ साथ महिलाओं के और बच्चों के लिए एक अलग चैप्टर बनाकर महिला सुरक्षा और बाल सुरक्षा का नया अध्याय भी चालू कर दिया गया है। आतंकवाद को रोकने के लिए आतंकवाद को परिभाषित किया है, संगठित अपराध की भी एक नई व्याख्या की है और 7 साल और उसके अधिक सजा वाली दफाओं के लिए एफएसएल को कंपलसरी किया है। प्रयागराज स्थले आयोज्यमानं माघमेलकम् उद्दिश्य जायमानानां सज्जतानां निरीक्षणार्थम् उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः प्रयागराजनगरं गतः। तत्र पुण्यावगाहनार्थम् आगम्यमानानां श्रद्धालूनां कृते कथमपि असुविधा न स्यात् एतदर्थं मुख्यमंत्री योगी आदित्यनाथः अधिकारिभिः समं मन्त्रणां समाचर्य सज्जतां समीक्षितवान्। सममेव असौ गंगायां पूजामपि अनुष्ठितवान्। तत्रैव मुख्यमंत्री योगी आदित्यनाथः जगद्गुरु रामानन्दाचार्यस्य 26-उत्तर-700तमे जन्मोत्सव समारोहे सम्मिलितः अभवत्। समारोहं सम्बोधयन् मुख्यमंत्री योगी उक्तवान् यत् जगद्गुरुः रामानन्दाचार्यः सनातनधर्मस्य रक्षायै कार्यं कृतवान्। यही प्रयागराज आज फिर इसकी उद्घोष कर रहा है कि जाति के नाम पर मत और संप्रदाय के आधार पर विभाजन हमारे लिए उसी प्रकार से सर्वनाश का कारण बन जाएगा जैसे बांग्लादेश के अंदर हम देख रहे हैं। बांग्लादेश के अंदर आप देख रहे होंगे कि जो बांग्लादेश के अंदर हो रहा है कोई बोल नहीं रहा है। सेकुलरिज्म के नाम पर ठेका लेकर के चलने वाले वे लोग जिनकी दुकानें हिंदू समाज को और सनातन धर्म को कमजोर करने और हिंदू समाज को तोड़ने की पूरी ताकत लगाती है, बांग्लादेश की घटना पर इनका मुंह बंद है। ऐषमः विश्वपुस्तकमेलकं नवदिल्ली स्थिते भारतमण्डपम् इत्यत्र आयोज्यमानमस्ति। भारतीय सैन्येतिहासः शौर्यं प्रज्ञा 570 इति विषये केन्द्रिते एतस्मिन् पुस्तकमेलके भारतीय सेनात्रयस्य राष्ट्रनिर्माणाय कृतङ्गतायै भूमिकायै समर्पितम् अस्ति, यत्र प्रायः 35 देशानां सहस्राधिकं प्रकाशकाः सहभागितां समाचरन्ति। ध्येयं यत् ऐषमः पुस्तकमेलके प्रवेशः शुल्कमुक्तः अस्ति। अत्रावसरे केन्द्रीय मंत्री धर्मेन्द्र प्रधानः उक्तवान् यत् पुस्तकानि समाजाय पथप्रदर्शकानि भवन्ति। असौ इतोपि कथितवान् यत् पुस्तकानि पुस्तकालयाः च भारतस्य सभ्यतायाः स्मृतेः अथ ज्ञानपरम्परायाः निरन्तरधारायाः संरक्षणं कुर्वन्ति।
केन्द्रीय खेलमन्त्री मनसुख माण्डवियाः राष्ट्रिय सुरक्षा परामर्शकः च अजीत डोभालः देहल्याः भारतमण्डपम् इत्यत्र ऐषमः विकसित भारत युवनेत्री सम्मेलनम् इत्येतस्य द्वितीयसंस्करणस्य उद्घाटनं विहितवान्। एतस्मिन् अवसरे मनसुख माण्डवियाः प्रधानमन्त्री मोदिनः तद् ऐतिह्यं लक्ष्यं सर्वसम्मुखं प्रस्तुतवान्, यस्मिन् रक्तदुर्गस्य प्राचीरात् 40,000,000,000 विकसितभारताय पञ्चप्राणस्य सङ्कल्पः दापितः आसीत्। असौ उक्तवान् यत् प्रधानमन्त्रिणः लक्ष्यं सार्वजनिकजीवने एवंविधस्य एकलक्षयुवनेतृत्वस्य सन्नद्धता अस्ति, यस्य कापि पारिवारिकी राजनीतिकी वा पृष्ठभूमिः मा भवेत् इति। अयं मञ्चः युवकेभ्यः विकसित भारत एट 2047 इत्येतद् लक्ष्यं प्राप्तुं नवीनान् विचारान् समाधानानि च प्रस्तोतुं गतिपरम् अवसरं ददाति। राष्ट्रीय स्वयंसेवक संघस्य सरसंघचालकः डॉक्टर मोहन भागवतः मथुरानगरे आयोजिते सनातन संस्कृति महोत्सवे उक्तवान् यत् अस्माकं समाजः एकः, अतः अस्माभिः भाषा जाति धर्म संप्रदायाधारेण भेदभावः नैव आचरणीयः। डॉक्टर भागवतः कथितवान् यत् अस्माभिः रामानुजसमानानां सत्पुरुषाणां जीवनेन एकता भक्ति सन्देशाः अनुकरणीयाः, ये हि समाजस्य हितचिन्तनम् उपदिशन्ति। संस्कृतस्य प्रचारप्रसारम् उद्दिश्य सततं संलग्ना संस्कृतभारती दिल्ल्याः शङ्करनगरे स्थिते RA गीता वरिष्ठमाध्यमिकविद्यालये प्रबोधनवर्गं सञ्चालितवती। संस्कृतभाषायाः अभ्यासार्थं सञ्चालितस्य एतस्य प्रबोधनवर्गस्य समापनसमारोहः गतदिने सञ्जातः। एतस्मिन् अवसरे संस्कृतभारत्याः उत्तरवर्तिक्षेत्रीयः मन्त्री कौशलकिशोरः तिवारी कथितवान् यत् संस्कृतभारती इति संस्थानं यूनां तादृशं वैश्विकं सङ्घटनमस्ति येन संस्कृतं प्रति अनुरागिणः सर्वे एव भारतीयाः सम्बद्धाः सन्ति। तत्रैव समारोहे अध्यक्षत्वेन उपस्थितः संस्कृतभारत्याः दिल्ली प्रान्तस्य उपाध्यक्षः केन्द्रीय संस्कृत विश्वविद्यालयस्य परीक्षा नियन्ता च प्रोफेसर पवनकुमारः उक्तवान् यत् यथा माता शिशुं परिपालयति तथैव संस्कृतभाषा भारतीयानां पालनपोषणे समर्था अस्ति। समारोहे मुख्यातिथित्वेन उपस्थितः दिल्ल्याम् आर्थिकापराधशाखायाः उपायुक्तः सुबोधकुमारः गोस्वामी प्रतिपादितवान् यत् शासने सः एव समर्थः यो हि ज्ञानचरित्रेण समन्वितः भवति, अथ एतत् संस्कृतशिक्षां विना नैव सम्भवम्। ईरान देशे प्रशासन विरोधि प्रदर्शनं तीव्रं जायमानमस्ति। प्रशासनेन प्रदर्शनकारिणः विरुध्य दृढक्रियान्वयनाय सञ्चेतना प्रदत्ता अस्ति। तावत् डोनाल्ड ट्रम्प इत्यसौ उक्तवान् यत् ईरान देशस्य दृष्टिः स्वातन्त्र्ये संयुक्तराज्यात् सर्वसम्भवसहयोगं कुर्यात् इति। समुद्रतटवर्ती दीवद्वीपे खेलो इंडिया इत्येतस्य द्वितीयसंस्करणस्य भव्यं समापनं सञ्जातम्। 5 दिनानि यावत् समायोजितायाम् एतस्यां प्रतियोगितायां क्रीडकैः स्वकं कौशलम् उत्साहः च प्रदर्शितः। स्वर्णत्रयं प्राप्य कर्णाटकदलेन क्रीडासु अधिगतं प्रथमं स्थानं, तत्रैव तमिलनाडुदलं द्वितीये, मणिपुरदलं च तृतीये स्थाने स्थितमस्ति। क्रीडासमापनसमारोहः सांस्कृतिकप्रस्तुतिभिः विशिष्टं सिद्धम्। प्रियाः वीक्षकाः, संस्कृतजगता सम्बद्धस्य वार्तावली कार्यक्रमस्य प्रसारणम् अद्य प्रातः 7 वादने भविष्यति। अवश्यम् अवलोकयन्तु। लोकस्तदनु वर्तते। संस्कृत एक भाषा ही नहीं, कहीं ना कहीं एक विचार परंपरा है, एक दर्शन परंपरा है। स्वामी जी ने कहा, God spoke once and he spoke in Sanskrit. सदा विवेकानन्दमयं सुविवेकमयं स्वानन्दमयम्। एतेन सहैव वार्ता संस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।